ॐ नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत् क्रोडीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दष्टयाद्रिमिव वज्रधरो ददार। जातो रुचैर्जनयत् श्रूयमान् सुयज्ञौ आकूतिषूनुरमरानथ दक्षिणायां लोकत्रयस्य महते महरदयदारतिं स्वायम्भुवेन मनुना हरिरेत्यनोक्तः। यज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचेयात्मशमलं गुणसङ्गपङ्कमस्मिन् विधूय कपिलस्य गतिं प्रपेदे। अत्रैरपत्यमभिकाङ्क्षत आहतुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः। यतपादपङ्कजपरागपवित्रदेहा योगर्धिमा पुरुभयं यदुहैहयाद्याः तप्तं तपो विविधलोकशिश्रेक्षया मे आदौ शनात स्वतपसः स चतुः शनोऽभूत् प्राकल्पसम्प्लवविनष्टमिहात्मतत्त्वं सम्यग् जगादमुनयो यदचक्षतात्मन् धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्त्वनङ्गप्रीतना घटितुं न शेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुत तेन दहन्त्यसह्यम् सोऽयं यदन्तरमलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनः श्रयेत। विद्धः सपत्न्युदितपत्रिभिरन्ति राज्ञौ बालोऽपि सन्नुपगतस्तपसे वनानि तस्माददादध्रुवगतिं गृणते प्रसन्नौ दिव्याः स्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुतपथगतं द्विजवाक्यवज्र विप्लुष्टपौरुषभगं निरये पतन्तम् त्रात्वार्थितो जगति पुत्रपदं च लेभे दुग्धावशोनि वसुधा सकलानि येन नाभेरसा वृषभ आशुषु देवि सूनोर्यो वै चचार समदृग्जडयोगचर्यां यतपारमहंसमृषयः पदमामनन्ति स्वस्थः प्रशान्तकर्णः परिमुक्तसङ्गः क्षत्रे ममाश भगवान् हयशीर्षाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवुरुषतिः श्वशतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः शोणिमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधावमरदानवयोथपानां मुनमथ्नताममृतलब्धयादिदेवः पृष्ठेन कच्छपवपुर्विदधार गोत्रं
निद्राक्षणोद्रिपरिवर्तकषाणकण्डूः त्रैविष्टपौरुभयहासनृसिंहरूपं कृत्वा भ्रमदभ्रुकुटिदष्टकरालवक्त्रं दैत्यैन्द्रमाशु गदयाभिपतन्तमारा दूरौ निपात्य विददारनखैः स्फुरन्तम् अन्तः शरशुर्बलेन पदे गृहीतो ग्राहेण योथपतिरम्बुजहस्तार्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थस्रवः श्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेयश्चक्रायुधः पतगराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्माद् धस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैर्वरजोऽप्यदितैः सुतानां लोकान् विचक्रमैमान् यदथाधियज्ञः क्षमां वामनेन जगृहे त्रिपदच्छलेन याचनामृते पथि चरन् प्रभुभिर्न चाल्यः नारथो बलेरयमुरोक्रमपादशौच मापः शिखाधृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्य दात्मानमङ्गशिरसा हरये भीमेने तोभ्यं च नारदभृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगम् ज्ञानं च भागवतमात्मशतत्वदीपं यद् वासुदेवशरणाविदुरञ्जशैवौ चक्रं च दिक्ष्वविहतं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसु दमं व्यदधात स्वकीर्तिं सत्यै त्रिपृष्ठौषधिं प्रथयश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्नां नृणां पुरुरुजां रुजआशु हन्ति यज्ञै च भागममृतायुर्वावरुन्ध आयुश्च वेदमनुशास्त्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मध्रुगोज्झितपथं नरकार्तिलिप्सु उद्धन्त्यशाववनिकण्टकमुग्रवीर्यस्त्रिः सप्त कृत्वा उरुधारपरश्वधेनौ अस्मत्प्रसादसुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन्वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत यस्मा अदादुदधिरूढभयाङ्गवेपो मार्गं सपद्यरिपुरं हरवददिधक्षोः दूरेषु हृन्मथितरोषशुशोणदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्तैर्विडम्बितककोब्जुषऊढहासं सद्यो शुभिः सह विनेष्यति दारहर्तुर्विस्फुरजितैर्धनुष उच्चरतोऽधिसैन्यै भूमेः सुरैतरवरोधविमर्दितायाः क्लेशव्ययाय कलयाशितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः
कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलूकिकायास्त्रैमासिकस्य च पदाशकटोपवृत्तः यदरिङ्गतान्तर्गतेन दिवि स्पृशोर्वा उन्मूलनं त्वितरथार्जुनयोर्न भाव्यम् यद वै व्रजै व्रजपशून् विशतो यपीथान् पालास्त्वजीव यदनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्व मुच्चाटयिष्यदुरगं विहरन् हृदिन्याम् तत्कर्मदिव्यमिव यन्निशिनिः शयानं दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यति व्रजमतो वशितान्तकालं नेत्रे पिधाय शबलो नधिगम्य वीर्यः गृह्णीत यद यदुपबन्धममुष्य माता शूलभं श्रुतस्य न तु तदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवेक्ष्य शङ्कितमनाः प्रतिबोधितासीत् नन्दं च मोक्षति भयाद् वरुणस्य पाशाद् गोपान् बिलेषु पिहितान् मयशूनुना च अह्न्यप्रीतं निशिशयानमतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैरमखै प्रतिहते व्रजविप्लवायौ देवेभिवर्षति पशून् कृपया रिरक्षुः धरतोच्छिलेन्द्रमिव सप्तदिनानि सप्त वर्षौ महेद्रमनघैककरे सलीलं क्रीडन् वने निशिनिशाकररश्मिगौर्यां राशोन्मुखः कल्पदायतमूर्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हरतुर्हरिष्यति शिरो धनदानुगस्य ये च प्रलम्बखरदर्दुरकेश्यरिष्ट मल्लैभकंशयवनाः कुजपौण्ड्रकाद्याः अन्ये च शाल्वकपिबल्वलदन्तवक्त्रौ सप्तोक्षशम्बरविदुरथरुक्मिमुख्याः ये वामृधेशमिति शालिन आत्तचापाः काम्बोजमत्स्यकुरुकैकयसृञ्जयाद्याः यास्यन्त्यदर्शनमलं बलपार्थभीमं व्याजाह्वयेन हरिणा निलयं तदीयम् कालेन मेलितधियामवमृश्य नृणां स्तोकायुषांश्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं सहि सत्यवत्यां वेदद्रुमं वितपसो विभजिष्यते स्म देवद्विषां निगमवर्तमनिनिष्ठितानां पूर्वभिर्मयेन विहिताभिर्दृश्यतुर्भिः लोकान् घ्नतां मतिविमोहमतिप्रलोभं वेषं विधाय बहुभाष्यत औपधर्म्यम् यर्ह्यालयेष्वपि शतां न हरेः कथास्युः पाखण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वधा वषडिते स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषयो नवये प्रजेशाः
स्थाने च धर्ममघमन्वमरावनीशाः अन्ते त्वधर्महरमन्युवशासुराद्या मायाविभूतय इमाः पुरुषक्तिभाजः विष्णोर्नुवीर्यगणनाङ्कतमोर्हतिः यः पार्थिवान्यपि कविर्विममैरजांसि चष्कम्भयः स्वरंहशास्खलता त्रिपृष्ठं यस्मात् त्रिशाम्यशदनादुरुकम्पयानम् नान्तं विदाम्यहममी मुनयोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतो परेये गायन् गुणान् दशशताननयादिदैवः शेषोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकम् ते दुस्तरामतितरन्ति च देवमायां नैषां ममाहमिति धीः स्वश्रीगालभक्ष्यै वेदाहमङ्गपरमस्य हि योगमायां योऽयं भवश्च भगवानथ दैत्यवर्यः पत्नीमनोः स च मनोश्च तदात्मजाश्च प्राचीनबर्हिर्रिभुरङ्गौ तद्ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्दविदेहगाधि रघ्वम्बरीशसगरागयनाहुषाद्याः मान्धात्रलर्कशतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तरयो दिलीपः सौभर्युतङ्कशिबिदेवलपिप्पलाद सारस्वतोद्धवपराशरभूरिषेणाः येन्यै विभीषणहनुमदुपेन्द्रदत्तौ पार्थारष्टिषेण विदुरश्रुतदेववर्याः ते वै विदन्त्यतितरन्ति च देवमायां स्त्रीशूद्रहोणशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षास्तिर्यग्जना अपि किमु श्रुतधारणायै शश्वतप्रशान्तमभयं प्रतिबोधमात्रं शुद्धं शमं सदशतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरैत्यभिमुखे च विलज्जमानां तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद्विदुरजस्रसुखं विशोकं सधैर्यं नियम्य यतयो यमकर्तहेतिं जह्युः स्वराडिव निपानखनित्रमिन्द्रः सश्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य शतः प्रसिद्धिः देहेष्वधातुविगमेऽनुविशीर्यमाणे व्योमैव तत्र पुरुषो न विशीर्यतेजः सोऽयं ते विहितस्तातौ भगवान् विश्वभावनः समासेन हरेर्नान्यदन्यस्मात् सदसच्चयतौ इदं भागवतं नाम यन्मे भगवतोदितं संग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति संकल्प्य वर्णयौ
मायां वर्णयतो मुष्यौ ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मा न मुह्यति। ओम जय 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 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे सप्तमः। श्रीकृष्णार्पणमस्तु।